प्रतिवेशिनः अहितम्। स्वीकृतं कार्यं समापनीयम् इत्येव सङ्कल्पं कृतवान् त्रिविक्रमः। पुनरपि वृक्षस्य समीपं गत्वा वृक्षस्य शाखायां स्थितं शवं स्कन्धे स्थापितवान्। यथा पूर्वं मौनं श्मशानाभिमुखं प्रस्थितवान् च तदा शवान्तर्गतः वेतालः, राजन्, अगोचरशक्तिषु विश्वस्य यत्किञ्चित् महत्कार्यं साधयितुम् उद्युक्तः सन् भवान् कष्टम् अनुभवन् अस्ति इति मम भाति। यदि तत् सत्यं तर्हि भवतः हितार्थम् अहं भवन्तं किञ्चित् वक्तुम् इच्छामि। लोके सर्वे विषयाः केनचित् नियमेन बद्धा भवन्ति। अतः एव येषां ऋषीणां मुनीनां सन्यासिनां तव शक्तिः अस्ति ते अपि कदाचित् आत्मना साधितानां शक्तीनां विषये अवमानम् अनुभवन्ति। तादृशजनानां विषये जागरूकता आवश्यकी। एतस्य उदाहरणत्वेन अद्भुतशक्तिमान् अपि यः सामान्यजनस्य कारणतः अवमानम् अनुभूतवान् तादृशस्य सन्यासिनः कथां श्रावयामि, श्रद्धया शृणोतु तावत् इति अवदत्। अनन्तरं वेतालेन कथा आरब्धा। कस्मिंश्चित् ग्रामे वीरभद्रः नाम कश्चित् गृहात् बहिः उपविश्य पुराणं पठनम् आसीत्। तदा कश्चित् सन्यासी आगत्य भिक्षां देहि इति उक्तवान्। तत् श्रुत्वा वीरभद्रः, भवते भिक्षा दीयते चेत् मम कः लाभः इति पृष्टवान्। यदि भवान् मह्यं भिक्षां ददाति तर्हि भवता पुण्यं लभ्यते। तेन पुण्येन भवान् आजीवनं सुखेन जीवितुं शक्नोति। मरणानन्तरम् अपि भवान् स्वर्गं गन्तुं शक्तः भविष्यति इति उक्तवान् सन्यासी। तदा वीरभद्रः, पुण्यसम्पादनार्थं पुराणं पठितुं शक्यते, एतत्तु व्ययं विना भवति, परन्तु भवते आहारः दीयते चेत् तत्र व्ययः भवति। अतः अहं यत् प्रार्थयामि तत् भवान् ददाति चेत् भवते पूर्णोदरं भोजनं ददामि इति उक्तवान्। भवान् यत्किमपि प्रार्थयतु तत् दास्यामि अहम् इति उक्तवान् सन्यासी। मम गृहस्य पुरतः स्थिते गृहे देवशर्मा नाम कश्चित् पण्डितः अस्ति। सः दुःखं यथा अनुभवेत् तथा किञ्चित् वरं मह्यं ददातु। मम सुखं यथा भवेत् तथा अपरेण वरेण माम् अनुगृह्णातु च इति उक्तवान् वीरभद्रः। तदा सन्यासी उक्तवान्, भवती एकम् एव वरं दातुं शक्नोमि अहम्। तदपि भवतः सुखार्थं दातुं शक्यते, न तु अपरस्य कष्टार्थम्। मया दत्तस्य वरस्य कारणतः कदापि अन्यस्य कष्टं न भवेत् इति मम अपेक्षा इति। तच्छ्रुत्वा वीरभद्रः, गच्छतु भवान्, वृथा मम समयव्ययं किमर्थं कारयति इति सन्यासिनम् उक्तवान् कोपेन। सन्यासी ततः अग्रे गतवान्। तावता वीरभद्रस्य पत्नी बहिः आगत्य, अहो सन्यासिनः वरं भवान् किमर्थं निराकृतवान्? तम् एव वरं देवशर्मा स्वीकृत्य प्रयोजनं प्राप्नुयात् इति उक्तवती। तदा वीरभद्रः हसन्, मूर्खे, यस्य वरं दातुं शक्तिः भवति सः एवं वीथ्यां न अटति। उदरनिमित्तम् एवं वेषं धृतवान् अस्ति सः इति पत्नीम् उक्तवान्। तथा चेत् भवान् सन्यासिना सह किमर्थं तावत् सम्भाषणं कृतवान्? किमर्थं वा वरं प्रार्थितवान् इति पृष्टवती पत्नी। भोजनदानस्य आशां तस्मिन् जनयित्वा पूरयितुम् असाध्याम् अपेक्षां सम्प्रार्थ्य तं प्रेषयितुम् अहम् इष्टवान्, अतः तथा कृतवान् इति वीरभद्रः उच्चैः हसन् उक्तवान्। तच्छ्रुत्वा तस्य पत्नी कुतूहलेन वीरभद्रं पश्यन्ती, यदि सः भवतः अपेक्षानुगुणं वरद्वयम् अपि दद्यात् तर्हि भवान् किं कुर्यात् इति पृष्टवती। एषः सन्यासी शक्तिमान् तु न। एवं स्थिते किम् असम्भावस्य चिन्तनेन
इति उक्तवान् वीरभद्रः। मन्दं गच्छता सन्यासिना वीरभद्रस्य वचनं श्रुतं। सः देवशर्पणः गृहस्य पुरतः स्थित्वा भिक्षां देहि इति उक्तवान्। अनुक्षणम् एव द्वारम् उद्घाट्य आगतः देवशर्मा सन्यासिनं दृष्ट्वा, अहो, अद्य स्वर्गस्थस्य मम पितामहस्य जन्मदिनम् अस्ति। यावत् सः जीवितवान् तावत् अतिथिसेवां कुर्वन् एव आसीत्। तादृशस्य जन्मदिने सत्पुरुषाय भोजनदानम् अस्माकं कर्तव्यम् अस्ति। भवादृशम् आनेतुम् एव अहं प्रस्थितवान् आसम्। तावता एव भवान् आगतवान्, अतः आगच्छतु भवान् इति उक्त्वा आदरेण तम् अन्तः नीतवान्। तत्र सः सन्यासिनः पादौ प्रक्षाल्य मुखप्रक्षालनार्थं जलं दत्तवान्। देवशर्मणः पत्नी तस्य उपवेशनार्थं पीठं स्थापयित्वा स्वादिष्टं भोजनं परिवेशितवती। सन्यासिनः भोजनसमाप्तिपर्यन्तम् अपि देवशर्मणः सहोदरी चामरेण विजितवती। सन्तोषेण भोजनं कृत्वा सन्यासी देवशर्माणम् उक्तवान्, अतिथिसत्कारः भवतां परिवारे सुष्ठु भवति। एतस्मात् अहं सन्तुष्टः अस्मि। भवान् यत् प्रार्थयति तत् अहं दास्यामि इति। तदा देवशर्मा विनयेन सन्यासिनं नमस्कृत्य, स्वामिन्, मम सन्तोषार्थम् एव अतिथिसत्कारः मया क्रियते। भवतः फलापेक्षा क्रियते चेत् मम गृहं भोजनशाला भवेत्। भवतः सन्तोषः एव मम सन्तोषः। तत् विना अन्यत् किमपि न इच्छामि इति उक्तवान्। देवशर्मणः एतादृशवचनैः इतोपि सन्तुष्टः सन्यासी, अहं भवतः अतिथिः अस्मि। अतिथिदेवो भव इत्येव उक्तिः अस्ति। अतः भगवता वरः दीयते चेत् तस्य निराकरणम् उचितं न। तथा क्रियते चेत् अतिथेः अवमाननं कृतं भवति इति उक्तवान्। तदा देवशर्मा परिवारजनैः सह चर्चां कृत्वा किमपि निश्चित्य सन्यासिनम् उक्तवान्, स्वामिन्, वर्षात् पूर्वं मम पिता दिवङ्गतः। तदा आरभ्य मम माता मनोरोगिणी अस्ति। केनापि औषधेन सा स्वस्था न अभवत्। एतद् दुःखम् अस्मान् सर्वान् सदा बाधते। तस्याः मनोव्याधिं निवार्य सा पुनः यथा पूर्वं हसन्ती यथा भवेत् तथा करोतु भवान् इति। एतत् श्रुत्वा सन्यासिनः मुखं गम्भीरं जातम्। सः क्षणकालस्य मौनस्य अनन्तरं, वत्स, भवान् अतीव सज्जनः अस्ति। भवतः सज्जनस्वभावः भवतः शापाय भवेत्। अतः भवान् तादृशस्वभावं त्यजति चेत् भवतः माता स्वस्था भवेत्। भवतः मातुः निमित्तं भवान् किमपि कर्तुं सिद्धः अस्ति वा इति देवशर्माणं पृष्टवान्। स्वामिन्, भवतः वचनस्य आशयः एव मया न ज्ञायते किल इति उक्तवान् देवशर्मा। तदा सन्यासी वीरभद्रस्य वृत्तान्तं देवशर्माणम् उक्त्वा, वस्तुतः मम समीपे काचित् गुलिका अस्ति एव। तां गुलिकां मुखे स्थापयित्वा स्वसन्तोषार्थम् अपरस्य दुःखार्थं च यः वरद्वयं प्रार्थयति सः अनुक्षणम् एव फलं प्राप्नोति। यदि सः एकम् एव वरं प्रार्थयति तर्हि एकस्य फलम् अपि न लभ्यते, अन्यच्च विपरीतपरिणामः अपि भवेत्। भवते अहं तां गुलिकां ददामि। भवतः माता स्वस्था भूत्वा भवतां सन्तोषं जनयिष्यति। वीरभद्रस्य यथा दुःखं भवेत् तथा अन्यं वरं प्रार्थयतु। भवतः दुःखं करणीयम् इति तस्य मनसि दुर्भावना अस्ति। अतः भवान् एव तस्मिन् दुःखं जनयति चेत् तद् दोषाय न भवति इति उक्तवान्। एतस्मात् आश्चर्यचकितः देवशर्मा, स्वामिन्, वीरभद्रस्य आतिथ्यं स्वीकृत्य भवान् एतादृशीं गुलिकां तस्मै किमर्थं न दत्तवान्? एतस्य प्रभावेन वरद्वयं सम्प्रार्थ्य सः सन्तुष्टः जातः स्यात्।
अन्येषां दुःखकारणम् अहं न इच्छामि। मम माता एवम् एव अस्वस्था स्थास्यति चेदपि मम चिन्ता नास्ति। भवतः गुलिकां तु अहं न इच्छामि इति उक्तवान्। तस्य वचनं सन्यासी निराकुर्वन्, एतां गुलिकां वीरभद्रः प्राप्तुम् अनर्हः अस्ति। अतः एव अहं तस्य गृहस्य आतिथ्यं न स्वीकृतवान्। गुलिकां स्वीकर्तुं भवतः अर्हता अस्ति इति कारणतः एव भवते गुलिकां ददामि। भवान् यदि एतां गुलिकां तिरस्करोति तर्हि अतिथिसत्कारनियमः भवता उल्लङ्घितः भवति। वीरभद्रसदृशः भवतः गृहस्य पुरतः यावत् भवति तावत् भवतः अहितं निश्चितम्। अतः एतस्याः गुलिकायाः उपयोगं करोतु भवान् इति उक्त्वा देवशर्मणे गुलिकां दत्त्वा ततः निर्गतवान्। देवशर्मा गुलिकां मुखे स्थापयित्वा, मम माता यथा पूर्वं स्वस्था भवेत्, मम गृहं वृन्दावनं भवेत् इति वरं प्रार्थितवान्। तत् श्रुत्वा देवशर्मणः परिवारसदस्याः सर्वे दिग्भ्रान्ताः सन्तः, अहो, वरद्वयेन अपि अस्माकं हितम् एव भवेत्, तस्मात् कीदृशम् अनिष्टं सम्भवेत् इति न ज्ञायते इति उक्तवन्तः। तावती काले तत्र आगता वृद्धा, किं वत्स, सर्वे अत्रैव सन्ति, अहं तु अतीव बुभुक्षिता अस्मि। मम भोजनव्यवस्थां भवन्तः कुर्वन्ति उत न इति पृष्टवती। पूर्णतया स्वस्थां मातरं दृष्ट्वा सन्तुष्टः देवशर्मा, अम्बा, भवती यथा पूर्वं स्वस्था अभवत्, एतस्मात् मम सन्तोषः अभवत् इति वदन् मातुः भोजनव्यवस्थां करोतु भवती इति पत्नीं सूचितवान्। भोजनव्यवस्थां कर्तुं निर्गता तस्य पत्नी महता आश्चर्येण उक्तवती, किमिदं गृहं पूर्णतया परिवृत्तम् अस्ति, पाकशाला कुत्र अस्ति इत्येव न ज्ञायते मया इति। तदा सर्वे वृन्दावनरूपेण परिवृत्तं स्वगृहं दृष्ट्वा बहिस्तात् एतत् कथं दृश्यते इति द्रष्टुम् इच्छन्तः कुतूहलेन बहिः आगतवन्तः। एतत् सर्वं दृष्ट्वा प्रतिवेशी वीरभद्रः देवशर्मणः भाग्यं ज्ञात्वा असूयां प्राप्य स्वस्य दौर्भाग्यं स्मरन् उद्गतानि अश्रूणि राङ्कवेन मार्जयन् उपविष्टवान्। एवं वेतालः कथाम् उक्त्वा, भोः राजन्, सन्यासी तु अति शक्तिशाली इत्यत्र सन्देहः एव नास्ति, परन्तु स्वशक्तिविषये तस्य अपि भ्रमः अस्ति इति भासते मम। मया दीयमानया गुलिकया वरद्वयं लभ्यते। एकं वरं स्वसन्तोषनिमित्तम्, अपरं वरम् अन्यस्य दुःखनिमित्तं च प्रार्थयतु इति देवशर्मणम् उक्तवान् आसीत् सः। अन्यच्च द्वयमपि वरं स्वसन्तोषनिमित्तं प्रार्थ्यते चेत् अनिष्टं भवति इत्यपि जागरितवान् आसीत् सः। तथापि देवशर्मा वरद्वयम् अपि स्वसन्तोषनिमित्तम् एव प्रार्थितवान्। तस्मात् किमपि अनिष्टं तु न जातम्। वरद्वयस्य अपि फलं प्राप्तं देवशर्मणा। एतस्मात् स्पष्टतया ज्ञायते यत् सन्यासिनः शक्तिः अपरिपूर्णा इति। देवशर्मा अपि सन्यासिनः वचनं किमर्थं न पालितवान्? सन्यासिनः विषये तस्य अपि विश्वासः न आसीत् इति भावयितुं शक्यते किम्? एतादृशसन्देहानाम् उत्तरं जानन् अपि यदि भवान् न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति अवदत्। तदा त्रिविक्रमः, प्रवृत्तस्य सर्वस्य परिशीलनेन ज्ञायते यत् सन्यासी देवशर्मा चापि अधर्मं न कृतवन्तौ इति। स्वस्मै भिक्षाम् अवदत्तवान् वीरभद्रः यदा उपहासं कृतवान् तदा कोपेन शापं दातुम् अशक्ष्यत् सन्यासी, परन्तु सः तथा न कृतवान्। तादृशः धर्मात्मा अन्येषां द्वारा वीरभद्रस्य अहितं करोति इति चिन्तनम् अपि अनुचितं भवेत्। परन्तु मया दीयमानेन एकेन वरेण स्वहितम्
अपरेण वरेण अन्यस्य दुःखं च भवति इति यत् सन्यासी देवशर्माणम् उक्तवान् तत् देवशर्मणः धर्मबुद्धिं परीक्षितुम् एव आसीत्। एतत् ज्ञात्वा एव देवशर्मा कञ्चित् निर्णयं स्वीकृत्य स्वहितार्थं वरद्वयम् अपि उपयुक्तवान्। तस्मात् फलं प्राप्तवान् च। एतस्मात् स्वशक्तिविषये सन्यासिनः भ्रमः न आसीत् इति तु स्पष्टं भवति इति उक्तवान्। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा पूर्ववत् शाखाम् अवलम्बितवान्।